ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्म च दुःखविनाशकलिङ्गं तत्र नमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदमनकरुणाकरलिङ्गं रावणतत्त्वविभवसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्र नमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं मणिपतिचेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्र नमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं चितपापविनाशनलिङ्गं तत्र नमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावये भक्तिविरेवचलिङ्गं दिनकरकोटिप्रभाकरपरिवेष्टितलिङ्गं अष्टदरिद्रविनाशनलिङ्गं तत्र नमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवरपुष्पसदार्चितलिङ्गं परमपदं परमात्मकलिङ्गं तत्र नमामि सदा यपटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदति त्रिजलक्षुणाकारं त्रिनेत्रञ्चित्रियायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणं एकबिल्वं शिवार्पणं शास्त्रवेदपाण्डापणमूर्तिते अनेकवर्तकोटीनं एकबिल्ली जय ओम गुरुसहस्रैकं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् प्राणे स्वाहा विजय स्वाहा हृदय स्वाहा स्मरणे स्वाहा आहार पंचभोजन च ब्रह्मणि वेदं समर्पयामि ओम सिद्धेश्वर स्वामी भगवान की जय। एकदंता इतने प्रणो देवी सरस्वती वाचे वरवाचनीवते नाम विद्रिवतो
विश्वशंभवं विश्वनारायणं देवम् अक्षरं परमं वदा विश्वदा परमा नित्यं विश्वनारायणं हरे विश्वमेवेदं पुरुषोत्तमुपजीवते विश्वस्यात्मेश्वरकं शाश्वतं शिवमच्युतं नारायणमहाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः यच्च किञ्चित् सर्वं दृश्यते श्रूयते विवा ॐ श्री विष्णोराज्ञया प्रवर्तमानस्याद्य ब्राह्मणादित्य अपराधेषु द्राकल्पे वैवशतमन्वन्तरे कलियुगे प्रथमजन्मे भद्रशुभतखण्डे जम्बूद्वीपकन्या श्रीमता समेतस्य सीतारामचन्द्रदेवताभ्यो नमः ओम गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै हर हर शिव शंकर हर हर शिव शंकर नम्मी उन्नामुला Yeah.
స్వీకరించి ఒక లైన్గా క్రమపద్ధతిగా ఆ గ్రామాల నుండి లైన్ నుండి వచ్చేసి అందరూ కూడా భోజనం చేయాలని ఇక్కడ చేస్తాము. అలాగే ఈ రోజు యొక్క మన అన్నప్రసాదాన్ని మనకు అందిస్తున్న వారు దాతగా వ్యవహరించినటువంటి వారు అంకం సుధాకర్, మధులిక దంపతులు మరియు వారి కుటుంబం జితేష్ మరియు ప్రణయ్ వారందరికీ వారి కుటుంబానికి ఆ ఊరు పేరు కొరుట్ల వాస్తవ్యులు వారందరికీ ఆ చెప్పడంతో द्वितीय देवता पूजनञ्च महं करिष्ये इति संकल्पं करोमि पेट्कोंडि ओम पहि वा यस्मरेत् पार्वतीनाथं सभायाप्यन्दुति पुनरिकाक्ष पुनरिकाक्षाय नमः द्रव्यशुद्ध्यर्थम् आत्माशुद्ध्यर्थं संप्रोक्ष माता अन्नपूर्णेश्वरी माता की जय, ईश्वर महाराज की ओम स्वामी गोविंद अंदर गट्टिगा చెప్పండి Bye.
Shiva.